जानकीकान्तस्मरणं जय जय राम राम। श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीरामचन्द्र परब्रह्मणे नमः। अथ सुन्दरकाण्डम् प्रथमः सर्गः। ततो रावणनीतायाः सीतायाः शत्रुकर्षणः ईयेष पदमन्वेष्टुं चारणाचरिते पथि दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्म वानरः समुदग्रशिरो ग्रीवो गवां पतिरिव बभौ। अथ वैदूर्यवर्णेषु शाद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखम्। द्विजान् वित्रासयन् धीमानुरसा पादपान् हरन् मृगांश्च सुबहून् निघ्नन् प्रवृद्ध इव केसरी। नीललोहितमाञ्जिष्ठ पद्मवर्णैः सितासितैः स्वभावसिद्धैर्विमलैर्धातुभिः समलङ्कृतम् कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैस्तपन्नगैः। स तस्य गिरिवर्यस्य तलेनागवरायुते तिष्ठन् कपिवरस्तत्र हृदेनागैव बभौ। स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम्। अञ्जलिं प्राङ्मुखं कुर्वन् पवनायात्मयोनये ततो हि ववृधे गन्तुं दक्षिणो दक्षिणां दिशम्। प्लवङ्गप्रवरैर्दृष्टः प्लवने कृतनिश्चयः ववृधे रामवृद्ध्यर्थं समुद्र इव पर्वसु। निष्प्रमाणशरीरः सन् लिलङ्घयिषुरर्णवम् बाहुभ्यां पीडयामास चरणाभ्यां च पर्वतम्। स चचालाचलश्चाशु मुहूर्तं कपिपीडितः तरूणां पुष्पिताग्राणां सर्वं पुष्पमशातयत्। तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा। तेन चोत्तमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्राव मदमत्त इव द्विपः। पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः। मुमोच च शिलाशैलो विशालाः समनःशिलाः मध्यमेनार्चिषा जुष्टो धूमराजीरिवानलः। हरिणा पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि सत्त्वानि विनेदुर्विकृतैश्वरैः। स महान् सत्त्वसन्नादशैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च। शिरोभिः पृथुभिर्नागा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददंशुर्दशनैः शिलाः। तास्तदा सविषैर्दष्टाः कुपितैस्तैर्महाशिलाः जज्वलुः पावकोद्दीप्ता बिभिदुश्च सहस्रधा। यानि त्वौषधजालानि। तस्मिन् जातानि पर्वते विषघ्नान्यपि नागानां न शेकुः विषम्। भिद्यतेऽयं गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मादुत्पेतुः स्त्रीगणैः सह। पाणभूमिगतं हित्वा हैममासवभाजनं पात्राणि च महार्हाणि करकांश्च हिरण्मयान्। लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभाणि च चर्माणि खड्गांश्च कनकत्सरून्। कृतकण्ठगुणाः क्षीबा रक्तमाल्यानुलेपनाः रक्ताक्षाः पुष्कराक्षाश्च गगनं प्रतिपेदिरे।